Hello, hi to everyone. I welcome you all to my channel Mantro. Today I am here with Purusha Suktam. Purusha Suktam is a powerful humming from the Rig Veda. This emphasizes that every part of creation is a reflection of Purusha. Let's start. अथ पुरुषसूक्तं हरिः ॐ सहस्रशीरिखा पुरुखः सहस्राक्षः सहस्रपात स भूमिगुं सर्वतस्पृत्वा त्यजिष्ठद्दशाङ्गुलं पुरुख एवेदग्गुं सर्वं जदभूतं जच्चबाव्यं ओतामृतत्वशेषानोज्जदन्ने नातिरोहति एतावानश्य महिमातो ज्यायाश्च पुरुखः पादोष्यवृषवा भूतानि त्रिपादस्यामृतं देवी त्रिपादोर्ध्व उदयत्पुरुखः पादोषेहा भवत पुनः ततो विखवां व्यकरामसा सनानसने अभि ततो विराड जायत विराजो अधिपुरुखः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूतः सम्भृतं प्रखद्दाज्यं पशोस्ताश्चकरे वायव्यानारण्य ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहूतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दशवा अजायन्त ये के चोभयादतः गावो जग्निरे तस्माज्जाता अजावयः तां जज्ञं बरिः क्षिप्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्या रेखयश्च ये यत् पुरुखं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहु राजन्यः कृतः ऊरो तदस्य जदवैश्यः पदभ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः शूर्जो अजायत श्रोत्राद्वाजुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरक्षगुं शेषणोर्द्यौः समवर्तत पदभ्यां भूमिर्देशः श्रोत्रात् तथा लोकान् अकल्पयन् यत् पुरुखेण हविखा देवा यज्ञमतन्वत वसन्तोष्यासीदाज्यं गिरिक्म इदमः सरद्धविः सप्तास्यासन् परिधयस्त्रीः सप्तसमिधः कृताः देवा जद्यज्ञन्तन्वान अबधन् पुरुखं पशोम यज्ञेन यज्ञमयजन्तद्देवास्तानि धर्माणि प्रथमान्य सन्न तेहनाकं महिमानः सचन्त्र यत्र पूर्वे साध्याः सन्ति देवाः हरिः ॐ इति पुरुषसूक्तं सम्पूर्णम्. If you have liked this video, please do subscribe and turn on the notification.